सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन संतुष्टो बालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि
परिवृतं देवसुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। पुराणे गौरीखण्डे आदित्यकवचं सम्पूर्णम्।
कवचं ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्ता वालखिल्यादिभिर्वृतं देवसुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जिह्वं पातु जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठे
आदित्यकवचं ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्ता वालखिल्यादिभिर्वृतं देवसुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्कपातु तथा। जिह्वं पातु जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।
सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। पुराणे गौरीखण्डे आदित्यकवचं सम्पूर्णम्।
परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जिह्वं पातु जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। स्कन्दपुराणे गौरीखण्डे आदित्यकवचं सम्पूर्णम्। ॐ
परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यः सूर्यकवचं सदा। कवचं गृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुतिपातः प्रभाकरः घ्राणं पातु सदा भानो अर्क पातु तथा। जिह्वं पातु जगन्नाथः कण्ठं पातु विभावसु स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः। सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते आयतयामं तं कञ्ची द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः। रथारूढः समागतः तं दृष्ट्या सहस्तोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्तुवत्तदा वेदमूर्तिः महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यथा यमाविवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः यज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं स्तोत्रं महापुण्यं पवित्रं पापनाशनं यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। पुराणे गौरीखण्डे आदित्यकवचं